दशपुत्र समा कन्या दशपुत्रान् प्रवर्धयन् यत्फलं लभते मर्त्यः तल्लभ्यं कन्ययैकया। नमो नमः। प्रिय छात्राः, अद्य वयं सप्तमकक्ष्यायाः दीपकम् इति पाठ्यपुस्तकस्य दशमपाठं पठामः। पाठस्य नाम अस्ति दशमः त्वम् असि इति। अस्तु प्रियाः छात्राः, गतसप्ताहे संस्कृत ओलम्पियाड् परीक्षा अभवत्। तत्र भवत्सु के भागं गृहीतवन्तः? महोदये, वयं सर्वेपि भागं गृहीतवन्तः। शोभनं। तर्हि तत्र कः, का वा किमपि स्थानं प्राप्तवान्, प्राप्तवती वा? महोदये, विद्याधरः प्रथमं स्थानं प्राप्तवान्। हो, अभिनन्दनानि, हार्दाभिनन्दनानि विद्याधराय। तर्हि द्वितीयः कः? महोदये, सा प्रीतिः। अहो, बहु सुन्दरं, तस्याः अपि अभिनन्दनं। तर्हि तृतीये स्थाने कः, का वा अस्ति? महोदये, तृतीयं स्थानं हेमलता प्राप्तवती। अस्तु, तस्याः अपि अभिनन्दनम्। अन्ये केऽपि किमपि स्थानं प्राप्तवन्तः किम्? महोदये, अहं पञ्चमी अस्मि। महोदये, अहं चतुर्थः अस्मि। महोदये, अहं नवमी अस्मि। अहो, उत्तमम्। भवद्भ्यः सर्वेभ्यः आशीर्वादाः। तर्हि दशमः कोऽस्ति भोः? दशमस्य विषये वयं न जानीमः श्रीमती। अस्तु, चिन्ता मास्तु। वयम् अद्य एतादृशस्य अज्ञातस्य दशमस्य विषये एकां मनोहरां कथां पठामः। दशमः इत्यस्य कः अर्थः जानन्ति भवन्तः? सम्यक्। यः दश इति स्थाने प्रयुज्यते सः दशमः। अस्तु, तर्हि आगच्छन्तु। अधुना वयं पाठं पठामः, अवगच्छामः च। भवन्तः ध्यानेन शृण्वन्तु। नदीम् अगच्छन्। एकदा इत्युक्ते एकस्मिन् समये कति बालकाः नदीम् अगच्छन्? सत्यं, 10 बालकाः नदीम् अगच्छन्। किमर्थम् अगच्छन्? स्नानार्थम्, अर्थात् स्नानं कर्तुम् अगच्छन्। बालकाः स्नानार्थं कुत्र अगच्छन्? बालकाः स्नानार्थं नदीम् अगच्छन्। ते नदीजले चिरं स्नानम् अकुर्वन्। ततः ते नदीं तीर्त्वा पारं गताः। ते नदीजले किम् अकुर्वन्? ते नदीजले चिरं स्नानम् अकुर्वन्। चिरम् इत्युक्ते बहुकालपर्यन्तं। स्नानानन्तरं ते बालकाः नदीं तीर्त्वा पारं गताः। ततः इत्युक्ते तदनन्तरं। तीर्त्वा तरणं कृत्वा इति अर्थः। पारम् इत्युक्ते अपरपार्श्वम् इति अर्थः। तदा तेषां नायकः अपृच्छत्, अपि सर्वे बालकाः नदीम् उत्तीर्णाः? तदा तेषां नायकः किम् अपृच्छत्? अपि सर्वे बालकाः नदीम् उत्तीर्णाः इति नायकः अपृच्छत्। केषां नायकः अपृच्छत्? बालकानां नायकः अपृच्छत्। अपृच्छत् अर्थात् प्रश्नं कृतवान् इति अर्थः। तदा कश्चित् बालकः सर्वान्
पङ्क्तौ स्थापयित्वा अगणयत्। 1 2 3 4 5 6 7 8 9 इति। तदा इत्युक्ते तस्मिन् समये कश्चित् इत्युक्ते अज्ञातनाम अगणयत् अर्थात् गणनां कृतवान् इत्यर्थः। तदा कश्चित् बालकः कथं गणनां कृतवान्? आम्, 1 2 3 4 5 6 7 8 9 इति एवं प्रकारेण गणनां कृतवान्। परं सः तदा आत्मानं न अगणयत्। अतः सः अवदत्, अरे वयं 9 एव स्मः भोः, 10मः नास्ति। सः कं न अगणयत्? सत्यं, सः स्वं न अगणयत्। स्वम् इत्युक्ते आत्मानं। सः किम् अवदत्? सः अवदत्, अरे वयं 9 एव स्मः भोः, 10मः नास्ति। अपरः अपि बालकः पुनः आत्मानं त्यक्त्वा अन्यान् बालकान् अगणयत्। तदा अपि 9 एव आसन्। अपरः इत्युक्ते अन्यः अपरः अपि बालकः पुनः कति बालकान् अगणयत्? सः अपि पुनः 9 बालकान् एव अगणयत्। सः अपि स्वस्य गणनां न कृतवान्। अतः ते निश्चयम् अकुर्वन् यत् 10मः नद्यां मग्नः। ते विषण्णाः तूष्णीं च अतिष्ठन्। अतः इत्युक्ते अस्मात् कारणात् ते किं निश्चयम् अकुर्वन्? ते निश्चयम् अकुर्वन् यत् 10मः नद्यां मग्नः। मग्नः इत्युक्ते विलीनः। ते विषण्णाः किम् अकुर्वन्? ते विषण्णाः तूष्णीम् अतिष्ठन्। विषण्णाः इत्युक्ते दुःखिताः। तूष्णीम् अर्थात् मौनम्। तदा कश्चित् पथिकः तत्र आगच्छत्। सः तान् बालकान् दुःखितान् दृष्ट्वा अपृच्छत्, अयि बालकाः, युष्माकं दुःखस्य कारणं किम्? तदा तत्र कः आगच्छत्? सत्यं, तदा कश्चित् पथिकः तत्र आगच्छत्। पथिकः कान् दुःखितान् दृष्ट्वा अपृच्छत्? पथिकः तान् बालकान् दुःखितान् दृष्ट्वा अपृच्छत्। पथिकः किम् अपृच्छत्? पथिकः अपृच्छत्, अयि बालकाः, युष्माकं दुःखस्य कारणं किम् इति। तदा बालकानां नायकः अकथयत्, वयं 10 बालकाः स्नातुम् अत्र आगताः। इदानीं 9 एव स्मः। एकः नद्यां मग्नः इति। यदा पथिकः अपृच्छत् तदा बालकानां नायकः किम् अकथयत्? तदा बालकानां नायकः अकथयत्, वयं 10 बालकाः स्नातुम् आगताः। इदानीं 9 एव स्मः। एकः नद्यां मग्नः इति। पथिकः तान् अगणयत्। तत्र 10 बालकाः एव आसन्। सः नायकम् आदिशत्, त्वं बालकान् गणय।
सः नवबालकान् एव अगणयत्। पथिकः कान् अगणयत्? पथिकः तान् बालकान् अगणयत्। तत्र कति बालकाः आसन्? तत्र 10 बालकाः एव आसन्। तदा पथिकः किम् अकरोत्? तदा पथिकः नायकम् आदिशत् यत् त्वं बालकान् गणय। नायकः पुनः 9 बालकान् एव अगणयत्। सः स्वस्य गणनां न अकरोत्। गणनां दृष्ट्वा पथिकः ज्ञातवान् यत् नायकः स्वस्य गणनां न अकरोत्। तदा पथिकः अवदत्, दशमः त्वम् असि इति। तदा पथिकः किम् अवदत्? तदा पथिकः अवदत्, दशमः त्वम् असि इति। तर्हि दशमः कः? यः गणनाम् अकरोत् सः एव दशमः। सः आत्मानं विहाय अन्येषां गणनां कृतवान्, स्वस्य गणनां न कृतवान्। अतः दशमः कुत्र अस्ति इति न ज्ञातवान्। किन्तु यदा पथिकः गणनां कृत्वा वदति यत् दशमः त्वम् असि, तदा तेषां ज्ञानं भवति, अवगमनं भवति यत् दशमः नद्यां मग्नः न, अस्माकं मध्ये एव अस्ति। तत् श्रुत्वा सर्वे प्रहृष्टाः भूत्वा अकथयन्, दशमः प्राप्तः, दशमः प्राप्तः इति। ततः सर्वे मिलित्वा आनन्देन गृहम् अगच्छन्। प्रहृष्टाः इत्युक्ते प्रसन्नाः, प्रमुदिताः, आनन्दिताः। प्रहृष्टाः भूत्वा सर्वे किम् अकथयन्? सत्यं, प्रहृष्टाः भूत्वा सर्वे अकथयन् यत् दशमः प्राप्तः, दशमः प्राप्तः इति। तदनन्तरं सर्वे आनन्देन गृहम् अगच्छन्। अस्तु, कथां श्रुत्वा वयं किं ज्ञातवन्तः? अर्थात् कथायाः सन्देशः कः? अस्माकं सर्वेषां पार्श्वे सामर्थ्यं तु अस्ति, तदपि विशिष्टं सामर्थ्यं, विशिष्टा प्रतिभा। किन्तु आपत्काले स्वसामर्थ्यस्य, स्वप्रतिभायाः च स्मरणं न भवति। यदा अन्यः स्मारयति, दर्शयति, तदा स्वसामर्थ्यस्य स्मरणं भवति। अस्तु, भवन्तः भवत्यश्च पाठस्य अर्थं ज्ञातवन्तः खलु? दशमः त्वम् असि, एतस्य अर्थः कः? आम्, सत्यं, दशमः इत्युक्ते कः अर्थः? यः 10 इति स्थाने अस्ति सः दशमः। यः 1 इति स्थाने अस्ति सः कः? सः प्रथमः। यः 2 इति स्थाने अस्ति सः द्वितीयः। यः 3 इति स्थाने अस्ति सः तृतीयः। यः 4 इति स्थाने अस्ति सः चतुर्थः। यः 5 इति स्थाने अस्ति सः पञ्चमः। यः 6 इति स्थाने अस्ति सः षष्ठः। यः 7 इति स्थाने अस्ति सः सप्तमः। यः 8 इति स्थाने अस्ति सः अष्टमः। यः 9 इति स्थाने अस्ति सः नवमः। अत्र इदम् अवधेयं यत् संख्यावाचक शब्दानां पूरणार्थे प्रथमः,
द्वितीयः, तृतीयः इत्यादि शब्दाः प्रयुक्ताः भवन्ति। यथा एकम् इत्यस्य पूरणार्थे त्रिषु लिङ्गेषु रूपाणि क्रमशः एवं भवन्ति। प्रथमः, प्रथमा, प्रथमम्। एवमेव द्वे इत्यस्य पूरणार्थे द्वितीयः, द्वितीया, द्वितीयम्। त्रीणि इत्यस्य पूरणार्थे तृतीयः, तृतीया, तृतीयम् इत्यादयः। तथैव अग्रेपि चतुर्थः, पञ्चमः, षष्ठः, सप्तमः, अष्टमः, नवमः इत्यादयः। अस्मिन् पाठे आगतानि वर्तमानकालिकानि क्रियापदानि कानि सन्ति? अस्ति, असि, स्मः। अस्मिन् पाठे आगतानि भूतकालिकक्रियापदानि कानि सन्ति? अगच्छन्, अकुर्वन्, अपृच्छत्, अगणयत्, अवदत्, आसन्, अतिष्ठन्, आदिशत्, अकथयन्, आगच्छत्। एतानि सर्वाणि प्रथमपुरुषे एव सन्ति। अस्मिन् पाठे त्वाप्रत्ययान्तानाम् अव्ययानाम् अपि प्रयोगः अस्ति। यथा तीर्त्वा, स्थापयित्वा, त्यक्त्वा, दृष्ट्वा, श्रुत्वा, भूत्वा, मिलित्वा। पाठे आगतानि अव्ययपदानि कानि इति पश्यामः। किं नाम अव्ययम्? यस्मिन् पदे परिवर्तनं न भवति तद् अव्ययम्। एकदा, अपि, तदा, यत्, तूष्णीं, तत्र, इदानीम्, एव इत्यादयः। अस्मिन् पाठे पठिताः अंशाः एते सन्ति। संख्यावाचकाः एकं, द्वे, त्रीणि इत्यादयः। भूतकालिकक्रियापदानि अगच्छन्, अपृच्छत् इत्यादीनि। त्वान्तशब्दाः मिलित्वा, भूत्वा इत्यादयः। आज्ञार्थकक्रियापदानि गणय इत्यादीनि। अद्य वयं दशमः पाठः दशमः त्वम् असि इति पठितवन्तः। अस्य अभ्यासभागम् अपि अग्रे यथाकालं पठिष्यामः। तावत् एकं गीतं गायामः। मम 10 अङ्गुल्यः। भवन्तः सर्वेपि गायन्तु, मिलित्वा गायामः। मम 10 अङ्गुल्यः, द्वौ मम कर्णौ। मम 10 अङ्गुल्यः, द्वौ मम कर्णौ। एका दीर्घनासिका, एका दीर्घनासिका, द्वे मम नेत्रे। एका दीर्घनासिका, द्वे मम नेत्रे। बहवः दन्ताः, बहवः दन्ताः, एका जिह्वा, एका जिह्वा। शोभनम्। एकं वदनं देवकीर्तनाय, एकं वदनं देवकीर्तनाय। नमो नमः। धन्यवादः। जयतु संस्कृतं, जयतु भारतम्।